श्रीगुरुभ्यो नमः हरिः ओम् अथ ध्यानम् पीताम्बरङ्करविराजितशङ्खचक्रकौमोदके सरसिजं करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयम् अष्टमं दशकं प्रलयवर्णनं एवन्तावत् एवं तावत्प्राकृतप्रक्षयान्ते ्राह्मे कल्पे ह्यादिमे जन्माम् ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिञ्चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्य तावन्मिताश्च रजनीर्बहुशोनिनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः प्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशाहर्मुखकृत्य तुल्याम् सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां प्रबोधनसमास्ति तदापि सृष्टिः पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकम् परार्धमतिवृत्त्य हि वर्तते असौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् ीनावसानेथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलील्ये जगन्ति चत्वज्जठरं समीयुः तदेदमेकार्णवमास विश्वं तवैव वेषे फणिराजिशेषे जलैकशेषे भुवने आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्ति व्रजेन चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धां प्रबोधय त्वां किल विश्वनाथ विशुद्ध्य च त्वं जलगर्भशायिन् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददाथ दृष्टिम् ततस्त्वदीया दयिनाभिरन्द्रात् उदञ्चितम् किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमाला संक्षेपरूपम् मुकुलायमानम् तदेतदम्भो

स पद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापिदपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालय वास इति श्रीमन्नारायणीये प्रलयवर्णनं चेति अष्टमं दशकं समाप्तम् नारायणाखिलगुरो नारायणाखिलगुरो ॐ नमः हरिः ओम् ओम अथ ध्यानम् पीताम्बरं करविराजितशङ्कचक्रकौमोदकिं सरसिजङ्करुणा समुद्रं राधासहायमदिसुन्दरमन्त आसं वातालये शमनिशं कृति भावयामि ॐ नमो भगवते वासुदेवाय ओम श्री कृष्णाय परब्रह्मणे नमः अथ श्रीमन नारायणीयम अष्टमं दशकम् प्रलयवर्णनम जगत् सृष्टि प्रकार वर्णनच एवन्तावत् प्राकृत प्रक्षयान्ते ब्रह्मे कल्पे ख्यादि मे लब्ध जन्मा ब्रह्मा भूय स्वत्त एवप्य वेदां सृष्टिं चक्रे पूर्व कल्पोपमानं सोयं चतुर्थ युग सकस्रमितान रजनीर्पकुशोनिनाय

दिनावसाने अम्बसानीत की सुषुप्ति काम स्वहि सन्निलिल्ये जगन्ति चत्व छतरम समीयुयो ततेतमे कारनम मम स विश्वम तपयव నంత సానుభవస్వయోగనిద్రా పరిముద్రిదాత్మా కాశక్తి ప్రళయావసే ప్రబోధయేద్యా దిశ దాఖిలాధ ప్రసూత పరిసుప్తక్తి ప్రచేనం

తథేతదంభోరుహకుమంతే కళే భార్యోయే ప్రూఢం బగిర్ని పరిత స్ఫురద్భి స్వతం నృతం తంపుల్లపత్రే నితరా విచిత్రే తస్ భవద్వీర్యృతే సరోజే సపద్మజన్మాదిరా విరాశి స్వయం ప్రబుద్ధాఖిల వేదరాశి అరాత్మను పద్మకల్పే మిత్తముత్ పిత పద్మోని అనంతభూమా మమరోశిం విరుతి వాతాయ వాసవిష్ణు ఇది శ్రీమన్నాయీ പ്രളയവർണനം ജഗത്തൃഷ്ടി പ്രകാരണനേതി അഷ്ടം ദശകം സമാണി ഭഗവന്നമസ്തേ നാരായോ ഭഗവന്നമസ്തീഗുരുഭ്യോ നമ ഹരി ഓ അഥ पीताम्बरङ्करविराजितशङ्गचक्रकौमोदकी सरसिजं करुणासमुद्रम् राधा सहायमतिसुन्दरमन्दहासं वातालये शमनिशं कृदि भावयामि ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयम् अष्टमं दशगम् प्रलयवर्णनम् जगत्सृष्टिवर् प्रकारवर्णनञ्च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे जन्मा ब्रह्मा भूयस्त्वत्तये वाप्य वेदान् सृष्टिञ्चक्रे पूर्वकल्पोपमानाम् सोऽयं च दुर्युगसहस्रमितान्यहानि तावन्मिताश्चरजनिर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं सफवत् प्रसादात् प्राग् च सुप्तप्रबोधनसमास्ति तदापि सृष्टिः पञ्चाशतब्दमथुना स्ववयोऽर्थरूपम् एकं परार्थमतिवृत्त्यै वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि पुमन् पश्चादिनावतरणे च भवद्विलासान् दिनावसानेथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलील्ये जगन्ति च त्वज्जठरम् समीयुः तदेदमेका विश्वम् तवैव वेषे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनंद सानुभवस्वन निद्रा पी परिमुद्रितात्मा कालाख्यशक्ति प्रलयावसाने प्रबोधेशता किलाद प्रसुप्त परसुप्तशक्ति व्रजे नत्र किल जीवता चतुर्युगा सहस्रमेवि प्रसुप्ते पुनरद्वितीये कालाख्य शक्ति प्रथम प्रबुद्धा प्रबोधयत्वां किल विश्वनाथ विबुध्य चत्वं जलगर्भशायिन विलोक्य नौकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददात्र ततस्त्वदीया दैनाभिरन्थात् उदञ्चिदं किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमालासङ्ख्येपरूपं मुकुलायमानम् तदेतदम्भोरुह कुड्मलन्ते कले बरातोयपथे प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः स्वथामभिर्ध्वान्तमलन्यकृन्तत् सम्फुल्लपत्रे नितराविचित्रे तस्मिन् भवद्वीर्यधृते सरोजे पद्म जन्मा विथिरा विरासीत स्वयं प्रबुद्धा खिल वेद राशि ही अस्मिन् परात्मन अनुपात्म कल्पे त्वमुत्थमुत्थापित पद्मयोनि ही अनंत भूमा मम रोग राशि निरुंथिवाता लयवास विष्णु इति श्रीमन्नारायणीये प्रलय वर्णनम् चेति अष्टमं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते ॐ नमः हरिह पीताम्बरङ्करविराजितशङ्खचक्रकौमोदकीसरसिजङ्करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालये शमनिशं हृदि भावयामि ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयम् अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पीयादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं च सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय निद्राप्यसौ त्वयि स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् पुनरहर्मुखकृत्यतुल्याम् सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां च तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः एकं स्ववयोर्धरूपम्वृत्त्य हि वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पञ्चाद्दिनावतरणे च भवद्विला पश्चादिनावतरणे च भवत्विलासां दिनावसाने दिनाव भोजयोनि सुसुक्ति कामस्त्वय सन्निलिलय जगन्ति चत्वज्जखरम समीयुः तदेदमे कारणव मास तवैव वीशे खणिराजि जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्या दिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्ति रजेन तत्राखिलजीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधय त्वां किल विश्वनाथ विबुध्य च विलोक्य लोका न खिलान प्रलीनां तेश्वेव सूक्ष्म आत्मतया निजान्तस्थितेषु विश्वेषु ददात् दृष्टिम ततस्त्वदीया दयिना भिरन्ध्रा उदञ्चितं किंचन दिव्य पद्मं नीलीन संक्षेपरूपं मुकुलायमानम् तदेतदम्भोर्हकुड् मलन्ते कले बरात्तोयपथे प्ररूढं बहिर्निरीतं परितस्फुरद्भिः स्वधामभिर्ध्वान्तमलन्यकृन्तत् सम्फुल्लपत्रे नितरां विचित्रे

निरुन्धिवातालयवासविष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं नारायणाखिलगुरो ना भगवन् नमस्ते नारायणाखिलगुरो ना भगवन् नमस्ते ॐ श्रीगुरुभ्यो नमः हरि ॐ अतध्यानं पीताम्बरङ्गरविराजितशङ्घक्रकौमोदगी सरसिजङ्करुणासमुद्रं वातालयेश वातालयेशमनिशं कृति भावयामि ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयम् अष्टमं दशकम् प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनञ्च एवं तावत्प्राकृदप्रक्षयान्ते ्रह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्तवाप्यवेदान् सृष्टिञ्चक्रे पूर्वकल्पोपमानां सोऽयं सदुर्युकसकस्रमिधान्यहानिं तावन्मिदाश्च रजनीर्बकुसो निनाय निद्राय सौध्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरदोस्य रात्रिम् अस्मातृशां पुनरहर्मुककृत्य दुल्यां सृष्टिं करोत्यनुदिनं सभवत्प्रसादात् ्रह्म कल्पजनुषां च परायुषान्तु शुभप्रबोधन समास्ति तदा विसृष्टिः पञ्चाशदत्तमधुना एकं परार्तमधिवृत्य किवर्तदेसौ त्रान्त्यरातिजनितान् कथयामि भूमन् पश्चात् दिनावधरणे क्षभवद्विलासान् दिनावसानेत सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति छत्वज्जडरं समीयुः तते तते ता तथेतमेका ता तथेतमेकार्णव नवमासविश्वं तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्त्रानुभवस्वरूपः परिमुत्रिदात्मा कालाख्यसक्ता लयावसाने प्रबोधय प्रबोधयत्यातिशता किला तौ द्वया प्रसुप्तं परिसुप्तशक्त्यौ व्रजेन तत्रा किल जीवदाम्ना चतुर्युकाणां च सकष्टमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्ति

दयिनाभिरन्ध्रात् उथञ्चितं किञ्चन दिव्यपद्मं निलीननिशेषपदार्थमाला संक्षेपरूपं मुकुलाय मुकुलायमानं तथेततं पौरुकुप्मलं ते कलेबरातो यपदे प्ररूढम् फुरद्भिः स्वधामिद्वान्तमलं न्यकृन्तत् तं फुल्लभत्रे विचित्रे तस्मिन् भवद्वीर्यतृते सरोजे विधिरा विथिराविरासीत् स्वयं प्रबुद्धा किलवेतराशिः స్మిన్ పరాత్మన్నను పాత్మకల్పే క్మయోని అనంత ఉమరోగరాధి వాతయవాస విష్ణు ఇదిమన్నాయీయే ప్రళయవర్ణనం జగసృష్టి ప్రకారర్ణనం చేతి अष्टमं दशकं समाप्तं नारायणाकिल गुरु भगवन् नमस्ते नारायणाकिल गुरु भगवन् नमस्ते ओम श्री गुरुभ्यो नमः हरि ही ओम ध्यानम् पीतांबरं करविराजित शंखच कौ मोदकी सरसिजं करुणा समुद्रम् राधासहायमतिसुन्दरमन्दहासं वातालयेश शमनिशं हृदि भावयामि ओम नमो भगवते वासुदेवाय ओम श्री पर ब्रह्मणे नम अथ प्रलयवर्णनं अष्टम दशक प्रलयवर्णन जगत्सृष्टिप्रकार वर्णन चंता प्रक्षयान्ते ब्राह्मे कल्पे ह्यादि मे लब्ध जन्मा ब्रह्मा भूयस्वत्त एवाप्य वेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोयं चतुर्युग सहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशोनिनाय निद्रात्य सौत्वै निलीयस सृष्ट नैमित्ति प्रलयमाहुरतोस्य रात्रिम् अस्मादृशां पुनरहर मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं सभवत् प्रसादात् प्राग्ब्राह्मकल्पजनुषां च परायुषां तु पञ्चाशदददमधुना स्ववयोर्धरूपं एकं परादमतिवृत्यहि वर्तते स तत्रांत्य रात्रिजनितां भूमन पश्चाद दिनावतरनेच्छ भवद्विलासान दिनावसानीथ सरोजयोनिहि ते कामस्त्वै सन्निलिल्ल्ये जजन्ति चत्वज्जठरं समीयुहु तदेदमे कारनवमास विश्वं तवैव वेषे भनिरजिशेषे जलैच शेषे भुवनस्नशेषे आनंदसांद्रानुभवस्वरूपः स्वयोगनिद्रापरिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिं व्रजेन चतुर्युगानां च सहस्रमेवम् स्वयि प्रसुत्ते पुनरद्वितीये कालाख्यशक्ति प्रथम प्रबुद्धा प्राबोदयत्वां किल विश्वनाथ विबु्य चंजलर्भशाईन विलोक्य लोकानखिला प्रलीना तेष्व सूक्षमात्मतया निजातु विश्व दृष्टि ततस्त्वदीया दैनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला सङ्क्षेपरूपं मुकुलायमानम् तदेतदंबोरुह कुद्मलंते कले बरातोय पथेर प्ररूढं बहिर निरीतं परितस्फुरत भी स्वधाम भिर्द्वान्त मलन्यकृंतत संफुल्लपत्रे नितरा विचि धृते सरोजे जन्मा विदिरा विरासी स्वयं प्रबुद्धा किल वेदराशि अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्तमुत्तापितः पद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालय इति श्रीमन्नारायणीये प्रलयवर्णनम् जगत्सृष्टिप्रकारवर्णनञ्चेति अष्टमम् दशकम् समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते गुरुभ्यो नमः हरि ओ अथ ध्यान पीतांबर विराजित्रकमोदी सरसी जरुद्र राधा सहायमतिसुंदर मंदसम पाताल हृदि भावयामे ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयम् प्रलयवर्णनम् जगत्सृष्टिप्रकारवर्णनम् एवन्तावत् तावत्प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे यादि में लब्ध जन्मा ब्रह्मा भूयस्वत्वाप्य वेदान सृष्टि चक्रे पूर्व कल्पोपमानां सोयं चतुर्युग सहस्रमितान्यहानी

दीना वसानेथ सरोजयोनिहि सुषुप्ति कामस्त्वयि सन्निलिल्ये जगन्ति चत्वज्जठरं समीयुः तदेदमे कार्णवमास विश्वम् तवैव वेषे पणिराजिशेषे शे। जलैकशेषे शे भुवनस्मशेषे जलैक शेषे भुवने स्म शेषे आनंद सांद्रानुभव स्वरूप स्वयोग निद्रा परिमुद्रितात्मा कालाक्ष शक्ति प्रलयावसाने प्रबोधयेत् यादिशता सुप्तशक्तु व्रजे नत्रखिल जीवधा चतुगा सहस्रमि प्रसुप्ते पुनरद्व कालाख्यशक्ति प्रथम प्रबुद्ध प्राबोधय किल विबुध्य चत्वं जलगर्भशायिन विलोक्य लोकान अखिलान प्रलीनान तेष्वेव सूक्ष्मात्मतया निजां तस्थितेषु विश्वेषु ददाथ दृष्टिं ततस्त्वदीया उदंचितं किंचन दिव्यपद्मं निलीन निशेष पदार्थ माला संक्षेप रूप मुकुलाय मानम तदे तदंभोलते कले बराथे प्ररूम बहिर्नीत परीतस्फुद्भि स्वधाम भिर्द्वान्तमलन्यं कृत

त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरुनराशिम् निरुन्धिवातालयवासविष्णो इति श्रीमन्नारायणीये प्रलयवर्णनम् जगत्सृष्टिप्रकारवर्णनम् चेति अष्टमम् दशकम् समाप्तम् नारायण अखिलगुरो भगवन् नमस्ते नारायण अखिलगुरो भगवन् नमस्ते ओम श्री गुरु नमः हरि ही ओम अथ ध्यानम ीताम्बरङ्करविराजितङ्खचङ्खचक्र चक, कौमोदकि सरसिजङ्करुणा समुद्रं राधासगायमतिसुन्दरमन्दहा त्वं वातालये शमनिशं हृदि भावयामि ॐ नमो भगवते वासुदेवाय ॐ श्री कृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयम् अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत्प्राक्कृदप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्वत्थ एवाप्यवेदान् सृष्टिञ्चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमिधान्यहानि तावन् विदाश्च रजनीर्बघुशो निनाय नित्यसौथयि निलीय समं स्वसृष्टैः

पञ्चाशतब्दमधुना स्वदयोऽर्थरूपम् एकम् परार्धमधिवृत्त्य हि वर्ततेऽसौ तत्रान्ध्यरात्रिजनितान् कथयामि भूमन् पश्चात्नावतरणे च भवद्विलासान् दिनावसानेत सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलील्ये जगन्ति चत्वज्झठरं समीयुः सतेतमेकार्णवमासविश्वम् तवैव वेषे फणिरादिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः सयोनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसानी प्रबोधयेत्यादिशाखिलादौ तया प्रसुप्तं परिषुप्तशक्त्यु व्रजेन तत्र अखिलजीवधाम्ना चतुर्युगानां च सहस्रमेवं तयि प्रसुप्त ते पुनरद्वितीये कालाख्यसक्ति प्रथमप्रबुद्धा प्राबोधय त्वां किल विश्वनाथ विदुत्य च त्वञ्जलगर्भक्षायिन् शा, विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव तितेषु विश्वेषु तदाथ दृष्टिम् ततस्वतीया दयिनाभिरन्द्रा उदञ्चितम् किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमाला सङ्क्षेपरूपम् मुकुलायमानम् ततेदतम्भोरुहः कुण्मलन्ते कले भरत्तो यपथे प्ररुढम् पहिर निरीतम् परिदस्पुरस्भिः स्वधाम वित्वांतमलण्यक्रन्द सम्पुल्लपत्रे निदरा विचित्रे तस्मिन् भवत् वीर्यदृधे सरोजे सपत्मजन्मा जन्मा विधिरा विरासी स्वयं प्रबुद्धाखिलवेदराशिः अस्मिन्परात्मन्ननुपात्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्दभूमा मम रोगराशिं निरुन्धिवातालयवासविष्णो इति श्रीमन्नारायणीये प्रलयवर्णनम् जगत्सृष्टिप्रकारवर्णनम् चेति अष्टमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते ॐ श्रीगुरुभ्यो नमः हरि वो अथ ध्यानम् ीताम् परङ्कर विराजितशङ्खचक्रकौ शंख सरसिजङ्करुणा समुद्रम् राधा सहायमतिसुन्दर मन्दहासम् वातालये श मणिशम् हृदि भावयामि नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयम् अष्टमम् दशकम् प्रलयवर्णनम् जगत्सृष्टिप्रकारवर्णनम् च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे यादिमे लब्धजन्म भृङ्गा भूयस्त्वत्त एवाप्यवेदान् चक्रे पूर्वकल्पोपमानान् सोऽयं सोऽयञ्चतुर्युगसहस्रमितान्यहानि तावन्मिदाश्च रजनीर्बहुशो निनाय नित्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमागुरतोऽस्य रात्रिम् अस्मादृशाम् पुनरगर्मुखकृत्यतुल्याम् तुल्याम् सृष्टिम् करोत्यनुदिनम् स भवत्प्रसादात् प्राभ्रम्भकल्पजनुषाम् च प्ररायुषाम् तु सुप्तप्रबोधनसमास्ति तथापि सृष्टिः पञ्चाशदप्तमधुना स्वय रूपम् एकम् पराथमधिवृत्य हि व्यर्थ वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चातिनावतरणे च भवद्विलासान् तिनावसानेथ सरोजयोनिः सुशुक्तिकामस्त्वयि सन्निलील्ये चकन्ति तच्छ्वच्छठरम् समीयुः तदेतमेका नवमास विश्वम् तवैव वेषे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्त्रानुभवस्वरूपः स्वयो परिमुद्रितात्मा कालाख्यशक्तिम् प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तम् परिसुप्तशक्तिव्रजेन तत्राखिल जीवधाम्ना चतुर्युगाणाम् च सहस्रमेवम् त्वयि प्रसुप्ते पुनरत्वितीये कालाख्य शक्ति प्रथम प्रबुद्धा प्रबोधयत्वां किल विश्वनाथ विबुद्ध चत्वं जलगर्भ शाशायिन विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस् स्थितेषु विश्वेषु तदाथ दृष्टिम् ततस्त्वदीया दयिनाभिरन्ध्रात् उदञ्चितम् किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थ माला सङ्क्षेपरूपम् मुकुलायमानम् तदेतदम्भोरुगकुण्मलन्ते कले परातोय पथे प्ररूठं बहिर्निरीतम् परितस्फुरद्भिः स्वथा स्वतामभिर्ध्वान्तमलै मलन्यकृन्त सम्फुल्लपत्रे नितरा विचित्रे तस्मिन् भवद्वीर्य सरोजे सपद्मजन्मा विधिराविरासीत् स्वयम् प्रबुद्धाखिलवेदराशिः अस्मिन् परात्मन्ननु पद्मकल्पे त्वमित्थमुत्थापिदवद्मयोनिगी अनन्तभूमा मम रोगराशिम् निरुन्थिवादालय वास इति श्रीमन्नारायणीये प्रलयवर्णनम् चेति अष्टमम् दशकम् समाप्तम् नारायणाखिलगुरो नारायणाखिलगुरो श्री गुरुभ्यो नमः हरि ओम अथ ध्यान पीतांबर विराजित चक्र कौमोदी सरसी जंकुणा समुद्रम राधा सहायमति सुंदर मंदहास पाताल मनिशं हृद भावया ओम नमो भगवते वासुदेवाय ओम श्री कृष्णाय परब्रह्मणे नमः अथ श्रीमणीय अष्टम दशक प्रलयवर्णन जगत्सृष्टिप्रकार वर्णन चंता ब्राह्मे कल्पे यादि में लब्ध जन्मा ब्रह्मा भूय स्वत्त एवाप्य वेदान सृष्टि चक्रे पूर्व कल्पोपमाना सोयं चतुर्युग सहस्र मितान्यानि तावन

सुशुद्धि काम स्वयं सन्निलिल्ये जगन्ति च त्वद्धटर समीयुः तदेदमे कार्णवमास विश्वम् तवैव वेशे भनिराजिशेषे जलैकशेषे भुवने स्मशेषे आनंद सांद्रानुभवस्वरूपः स्वयोग निद्रा परिमुद्रितात्मा कालाख्य शक्ति प्रलयावसाने प्रबोधयत्वा प्रबोधयत्या दिशता किलादौ त्वया प्रसुप्तं परिसुप्त शक्ति व्रजेन तत्राखिल जीवधाम्ना चतुर्युगाणां च सहस्रमेवं तो ये प्रसूति पुनराद्वितीय शक्ति प्रथमा प्रबोधा प्रबोधयत्वां विश्वनाथ है विभूत्यचत्वान जलगर भाषायन विलोकेलोकान अखिलान प्रलीनान तेब सूक्षास्थितु विश्व तदाथ दृष्टि ततस्वनारंद्रा उदित किंचन दिव्यपीन निशेष पदार्थमाला संक्षेपूप मुकुलायमानं

जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं भगवन्नमस्ते नारायणाखिलगुरु भगवन् नमस्ते ॐ श्रीगुरुभ्यो नमः ऐ अथ ख्यातम् ीताम्बरङ्करविराजितशङ्खचक्रकौ मोदकी तरसि शङ्करुणा समुद्रं राधासहायमतिसुन्दरमन्दहासं वातालये शमनिशं प्रति भावयामि ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयम् अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते रामे कल्पे यादि में लब्ध जन्मा ब्रह्मा भूयस्वत् स्वत्त्वा स्वत्त एवाप्य चक्रे पूर्व कल्पो पमानं सोयंचतुर्य युग रजनीर्बहुशोनिनाय नित्रात् यसो त्वय निलीय समं स्वस्त्रस्थैहि पुनरहर मुखकृत्य तुल्याम् त्रश्चिं करोत्यनुदिनं स भवत्प्रसादात् प्राग ब्राह्मण कल्पजनुषाञ्च परायुशान्तु सुक्त स्ति तदापि सृष्टिः पञ्चाशदब्धमधुनावयोर्धरूपम् स्वाव, एकम्परार्धमतिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवत् हिनाव सानैत सरोजयोनि सुशुक्ति कामस्वय सन्निल्ये जगन्ति चत्व चठरं पमियुहु तदेतमे कारणवमास विश्वम् ततैव वेशे क्षीराजिशेशे जनयकशेशे भुवने स्मशेशे आनंद सांद्रानुभवत्वरूपः स्वयोगनिद्रा परिमुद्रितात्माख्यवसाने त्वया प्रसुप्तं परिसुप्तशक्तिर्व्रजेन तत्राखिल जीवधाम्ना चतुर्युगाणां च सहस्रमेवम् प्रसुप्ते पुनरद्वितीये कालाख्य शक्ति प्रथम प्रबुद्धा प्राबोधय त्वां किल विश्वनाथ विभुज्य च त्वं जलगर्भशायिन विलोक्य लोकान अखिलान प्रवीणान तेष्वेष्व सूक्ष्मात्मतया निजान्तस्थितेषु ततः स्वदीया दैनाभिरन्द्रात् उदञ्चितं किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमाला सङ्क्षेपरूपं मुकुलायमानम् तदेतदम्भोरुहकुर्मलन्ते कलेभरात्तोयपते प्ररूढम् बहिर्निरीतं परितस्तुरद्भिः स्वधाम वीर भांतल मण्य कृत्तत सम्फुल्ल नितरा विचित्रे तस्मिन् भवत्वि तस्मिन् भवत्वीर्य धृते सरोजे सपद्म जन्मा विदिरा विरासी स्वयं प्रबुद्ध अखिल विश्वरा स्वयं प्रबुद्ध अखिल वेद अस्मिन् परात्मन् अनुपात्मकल्पे तमित्तमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालय इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सष्टिप्रकारवर्णनं चेति अष्टमं दशतं समाप्तम् ारायणाखिल गुरो भगवन् नमस्ते नारायणाखिलगुरो ध्यानम् पीताम्बरं करविरचितचक्रशङ्ख कौदो कौमोदकी सरसिजं करुणासमुद्रम् राधासहायम् अतिसुन्दरमन्दहासं वातालयेशम् अनिशं रति भावयामि हरि ओं श्रीगुरुभ्यो नमः ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अत अष्टमम् दशकम् प्रणयवर्णनम् जगत्सृष्टिप्राकाणवर्णनम् च एवं प्राक्षयन्ते ब्रामे कल्पे यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्तयेवाव्यदान् सृष्टिञ्चक्रे पूर्वकल्पोऽवमानाम् सोऽयम् चतुर्युगसहस्रमिदान्य तावन्मिदाश्च रजनीर्बहुशो निनाया निद्रात्यसौ त्वयि निलीय समम् स्वसृष्टैमित्तिकप्रलयमाहुरतोस्य रात्रिम् अस्मादृशाम्तुल्याम् सृष्टिम् करोत्यनुदिनम् स भवत्प्रसादात् प्राभ्रामकल्पजनुषाम् च परायुषां तु बोधनसमास्ति तथा वृषिष्टिः पञ्चाशदप्तमधुना स्वभयोद्ररूपम् एकम् परार्तमधिवृद्ध्य हि वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चा, पश्चात्तिनावतरणे च भवद्भिलासा दिनावसानेत सरोजयोनिः क्षुषुक्तिकामस्त्वयि सन्निल्ये जगन्ति च त्वजठरम् समीयुस् तते मे, कार्णवमास विश्वम् तवैवेचे पणिराज शेषे शे जलैक शेषे शे भुवन स्म शेषे शे आनंद सांद्र आनंद सांद्रमुस्वूप स्वयोग निद्रा पिमुद्रितात्मा का, कालाग्यशक्ति प्रलयावसानी प्रबोध इत्यादि चला तर्किलातौ त्वया प्रसुप्तम् परिसुप्तशक्तिव्रजे न जीवदात्म किल चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये काराग्यशक्तिप्रथं प्रथम् प्रबुद्धा

दयिनाभिरन्त्रात् उदञ्चितं किञ्चन दिव्यपद्मम् निलीन निश्चेश पदात्मा पदार्थमानसङ्क्षेपरूपम् मुकुळायमानम् तथेतम् बोरुह ते कळे परात्तोपदेढम् प्र, प्र, बहिर्निरीतम् परितस्फुरद्भिः स्वतामिभिर्त्वान्तमलम् न्यकृ न्यकृन्तत् सङ्गुल्लभद्रे निदरा विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे स पद्मजन्म विधिराभिरासीत् स्वयं प्रभोक्ता किल वेदराशिः अस्मिन् परात्मन्तननुपद्मकल्पे त्वमित्तमुक्तापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुद्धिवातालय वास विष्णु इति श्रीमन्नारायणीये प्रलयवर्णनम् चेति अष्टमम् दशकम् समाप्तम् नारायणा अखिलगुरु गुरु भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते